आदानं च तत् आदत्ते ऋणां प्रतिदिनं बलं वेगान् धारयेत्वात् विन्मुद्रक्षवटुटक्षुधां निद्रापासश्रमश्वास दृढा अश्रुक्षतिरेकसां वेगा सर्वेऽपि जायन्ते वेगो वीरनधारणैः निर्दिष्टं साधनं तत्र भूयिष्ठं हेतुतान् प्रति तथच्च अनेकधा प्राय पवनो यत् प्रकुप्यति दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भव भेषजक्षपिते पथ्यम् आहारैः गृहणं प्रमाण शालीषष्टिकगोधूम मुद्गमांसघृतादिभिः त्यागप्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतः देशकालात्मविज्ञानं सदृतस्यानुवर्तनं भूतादि अस्पर्शनम् उपायो निर्दिष्टश्च पृथक् पृथक् अथर्वविहिताशान्ति प्रतिकूलग्रहार्चनम् अनुत्पत्तेः समासेन विधिः एष प्रदर्शितः निजागन्तुविकाराणाम् उत्पन्नानां च शान्तये तं दोषधातुमलामूलं सदा वेगस्य तं चलः उत्साह उच्छ्वास निश्वास चेष्टा वेगप्रवर्तनैः सम्यक् गत्या च धातूनाम् अक्षाणां पाटवेन च अन्नगृह्णाति अविकृतः पित्तं पक्तुष्मदर्शनैः शुक्रुरुचिप्रभामेधा देशौर्यतनुमार्दवैः श्लेष्मास्थिरत्वस्निग्धत्व सन्धिबन्धक्षमादिभिः प्रीणनं जीवनं लेप स्नेहो धारणपूरणे गर्भोत्पादश्च धातूनां श्रेष्ठकर्मान्तमास्मृतः तेजोधातु ओजः तेजस्व धातूनां शुक्रान्तानां परं स्मृतम् हृदयस्थमपि व्यापी देहस्थितिनिबन्धनं स्निग्धं सोमात्मकं शुद्धं ईषद्लोहितपीतकं यत्नाशनीयतं नाशो यस्मिन् तिष्ठति निष्पद्यन्ते यतो भावा विविधदेहसंशया ओजक्षीयेत कूप शुद्धांशोकृष्णमादिभिः विवेकि दुर्बलो अभीक्ष्णं ध्यायति विदुरेन्द्रिये दुष्टाय दुर्मनारुक्षो भवेत् क्षामजगच्छे जीवने औषधं क्षीर रसात् तत्र भेषजम् ओजरुद्धविदेहस्य तुष्टिपुष्टिबलोदयः हिताहितं सुखदुःखम् आयुस्तस्य हिताहितं मानं च तच्च यत्रोक्तम् आयुर्वेदस्य उच्यते क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यश कर्माभ्यास क्वचित् चेति चिकित्सा नास्ति निष्फला रोगस्तु दोष वैषम्यं साम्य प्रकृतिरुच्यते सुखसौन्यकम् आरोग्यं विकारो दुःखमेव च निदाने मानव श्रेष्ठ सूत्रस्थाने तु वाग्भट शारीरेषु श्रुत श्रेष्ठ चरकस्तु